ॐ श्रीमहागणाधिपते नमः ॐ गुरुभ्यो नमः श्रीमहागणेशपञ्चरत्नम् मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नतासुभासुनाशकं नमामितं विनायकम् नतेतरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं नतादिकापदुत्तरम् सुरेश्वरम् श्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवत्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरम् मनस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिंचनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वनम् प्रपञ्चनासभीषणं धनञ्जयादिभूषणम् कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तिदन्तकान्तिमन्तकान्तिकात्मजम् हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेशपञ्चरत्नमादरेण योऽन्वहं प्रजल्पतिप्रभातके हृदिस्मरन् गणेश्वरम् महागणेशपञ्चरत्नमादरेण योऽन्महं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्